श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं पञ्चमः सर्गः। रामो लक्ष्मणेन सम्भाषमानः सीतां स्मृत्वा मदनदहनदग्धो विलपति। सा तु नीलेन विधिवत् स्वारक्षासु समाहिता सागरस्योत्तरे तीरे साधु सा विनिवेशिता। मैन्दर्श द्विविधैश्चोभौ तत्र वानरपुङ्गवौ विचेरतुश्च तां सेनां रक्षार्थं सर्वतो दिशम्। निविष्टायां तु सेनायां तीरे नदनदीपतेः पार्श्वस्थं लक्ष्मणं दृष्ट्वा रामो वचनमब्रवीत्। शोकश्च किल कालेन गच्छता ह्यपगच्छति। मम चापश्यतः कान्ताम् अहन्यं हनि वर्धते। न मे दुःखं प्रिया दूरे न मे दुःखं हृतेति च। एतदेवानुशोचामि वयोस्या हृति वर्तते। वाहि वातयत कान्ता तां स्पृष्ट्वा मामपि स्पृशा। त्वयि मे गात्र संस्पर्शश्चन्द्रे दृष्टिसमागमः। तन्मे दहति गात्राणि विषं पीतमिवाशये। हा नातेति प्रिया सा मां ह्रियमाणाय दब्रवीत्। तद्दियोगेन्धनवता तच्चिन्ता विमलाशिषां रात्रिं दिवं शरीरं मे दह्यते मदनाग्निना। अवगाह्यर्णवं स्वप्स्ये सौमित्रे भवता विना। एवं च प्रज्वलन् कामो न मां सुप्तं जले दहेत्। बह्वे तत् कामयानस्य शक्यमेतेन जीवितुं यदहं सा च वामोरूरेकां धरणिमाश्रितौ। केशरस्येव केशरः सोदकस्य निरूदकः। उपस्नेहेन जीवामि जीवन्तीं यच्छृणोमि तां। कदा नु खलु शुश्रोणीम् शतपत्रायते क्षणां। विजित्य शत्रून् द्रक्ष्यामि सीतां स्पीतामिव श्रियं। कदा सुचारु दन्तोष्टं तस्याः पद्मविवाननम्। ईषद्दुन्नाम्य पास्यामि रसायनमिवातुरः। तौ तस्या सहितौ पीनौ स्तनौ तालफलौ फलोपमौ। कदा नु खलु खलु सोत्कम्पौ हसन्त्या मां भजिष्यतः। सा नूनमसितापाङ्गी रक्षो मध्यगता सती। मन्नाता नाथहीनेव त्रातारं नाधिगच्छति। कथं जनकराजस्य दुहिता मम च प्रिया। राक्षसी मध्यगाशेते स्नुषा दशरथस्य च। अविक्षोभ्यानि रक्षांसि सा विधूयोत्पतिष्यति। विधूय जलदान् नीलान् शिलेखाशरद्विशरत्स्विव। विधूय जलदान् नीलान् च शिलेखा शरत्स्विव। स्वभावतनुकानूनं शोकेनानशनेन च। भूयस्तनुतरा सीता देशकालविपर्ययात्। कदा नु राक्षसेन्द्रस्य विधायोरसि सायकान्। शोकं प्रत्याहरिष्यामि शोकमुत्सृज्य मानसम्। कदा नु खलु मे साध्वी सीतामर सुतोपमा। सोत्कण्ठा कण्ठमालभ्य मोक्षत्यानन्दजं जलं। कदा शोकमिमं घोरं मैथिली विप्रयोगजं। सहसा विप्रमोक्ष्यामि वासशुक्
क्लेतरं यथा एवं विलपतस्तस्य तत्र रामस्य धीमतः दिनक्षयान् मन्दवपुर् भास्करोऽस्त अस्तमुपागतः आश्वासितो लक्ष्मणेन रामसन्ध्यामुपासत स्मरन् कमलपत्राक्षीं सीतां शोककुलीकृतः। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे पञ्चमः सर्गः।